श्रीसूर्यस्तुतिः। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते, सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहं। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः, जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्यं यस्मिन् स्पष्टं विभासते, स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा, तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः, सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहः चोष्णता प्राणधारणं, यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजाः, प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूयतेनेन विश्वं यत् सविता तेन कथ्यते, सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु, यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभाशान्तिदारात्रौ चन्द्रे तारागणेषु च, निखिलं याति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः, एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं, गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमिति स्वरन्नेति स सूर्य इति कथ्यते, स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा, विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथैकस्मिन् द्विचन्द्रस्त्वं तथैवाज्ञानयोगतः, यस्मिन् जीवेश्वराभास्तं तं सूर्यं प्रणतोऽस्म्यहम्। यथैव योऽग्निनीलस्त्वं यथा नीरं मरुस्थले, यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः, इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामित तेजसे, नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः, नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च, नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमो द्युमणये निशां। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे, नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तयोर्ध्वतः, वामतः सव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः, आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपार विद्यां सद्बुद्धिमेवं च सतां सुसंगं, भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते, सायंकाले च यो रुद्रस्
तं सूर्यं प्रणतोऽस्म्यहं। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्यं यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैव तपनाद् वृष्टिरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभाशान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं याति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमिति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथैकस्मिन् द्विचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं तं सूर्यं प्रणतोऽस्म्यहम्। यथैव योऽग्निनीलस्त्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्यायामि ततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमनये निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तयोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ आरोग्यमैश्वर्यमपार विद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं
तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यं यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद् वृष्टिरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभाशान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं याति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमिति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं तं सूर्यं प्रणतोऽस्म्यहम् यथैव योऽग्निनीलस्त्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामि ततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमनये निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तयोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ते चावां सच्चित्सुखात्मकौ आरोग्यमैश्वर्यमपार विद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यं यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो
तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम् यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् क्रियाशक्तिस्तथोत्साहः चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम् यस्यैव तपनाद् वृष्टिरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम् सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम् सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम् यत्प्रभाशान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं याति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम् मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम् गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम् य ओमिति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहम् रज्जसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् यथैकस्मिन् द्विचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं तं सूर्यं प्रणतोऽस्म्यहम् यथैव योऽग्निनीलस्त्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम् प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम् मित्राय रवये तुभ्यं सूर्यायामि ततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमनये निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तयोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ते चावां सच्चित्सुखात्मकौ आरोग्यमैश्वर्यमपार विद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम् सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम् अंचतीत्यात्मनो लक्ष्यं यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम् बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा
तं सूर्यं प्रणतोऽस्म्यहं यं विनेवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं क्रियाशक्तिस्तथोत्साहः चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहं यस्यैव तपनाद् वृष्टिरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहं सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहं सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहं यत्प्रभाशान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं याति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम् आदित्योऽसौ यतो ब्रह्मा श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहं मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहं य ओमिति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहं रज्जसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं यथैकस्मिन् द्विचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं तं सूर्यं प्रणतोऽस्म्यहं यथैव योऽग्निनीलस्त्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहं प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयी तनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहं मित्राय रवये तुभ्यं सूर्यायामि ततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः नमो मरीचये तुभ्यं आदित्याय नमो नमः दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे सहस्ररश्मये तुभ्यं घृणिने च नमो नमः हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे मार्ताण्डाय नमस्तुभ्यं नमोद्युमनये निशां चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तयोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ते चावां सच्चित्सुखात्मकौ आरोग्यमैश्वर्यमपार विद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहं सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहं अंचतीत्यात्मनो लक्ष्यं यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहं यं विनेवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्
तं सूर्यं प्रणतोऽस्म्यहं। क्रियाशक्तिस्तथोत्साह चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहं। यस्यैव तपनाद्वृष्टिर्वृष्टिरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहं। सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहं। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहं। यत्प्रभाशान्ति रात्रौ चन्द्रे तारागणेषु च निखिलं याति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहं। य ओमिति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहं। रज्जसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं। यथैकस्मिन् द्विचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं तं सूर्यं प्रणतोऽस्म्यहं। यथैव योऽग्निनीलस्त्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहं। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहं। मित्राय रवये तुभ्यं सूर्यायामि ततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमनये निशां। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तयोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ते चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपार विद्यां सद्बुद्धिमेवं च सतां सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहं। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगदात्मेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अंचतीत्यात्मनो लक्ष्यं यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। बाह्यं बाह्यप्रकाशेन ज्ञानेनैवान्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्तथोत्साह चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च
तं सूर्यं प्रणतोऽस्म्यहं। यस्यैव तपनाद्वृष्टिरन्नं ततः प्रजाः प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहं। सूयतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहं। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहं। यत्प्रभाशान्तिदारात्रौ चन्द्रे तारागणेषु च निखिलं याति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्मा श्रुतिभिर्गीयते मुहुः एकमेवाद्वयं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहं। य ओमिति स्वरन्नेति स सूर्य इति कथ्यते स्वरूपं यो दिशत्येवं तं सूर्यं प्रणतोऽस्म्यहं। रज्जसर्पस्य रज्जुर्हि सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहं। यथैकस्मिन् द्विचन्द्रस्त्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभास्तं तं सूर्यं प्रणतोऽस्म्यहं। यथैव योऽग्निनीलस्त्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहं। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः इत्यादि नामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहं। मित्राय रवये तुभ्यं सूर्यायामि ततेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूष्णे भर्गाय स्वर्णगर्भाय ते नमः। नमो मरीचये तुभ्यं आदित्याय नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे। सहस्ररश्मये तुभ्यं घृणिने च नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमोद्युमनये निशां। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे। नमो अज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तयोर्ध्वतः वामतः सव्यतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्रह्मणश्चैकरूपतः आवयोरन्तरं नास्ति चावां सच्चित्सुखात्मकौ। आरोग्यमैश्वर्यमपार विद्यां सद्बुद्धिमेवं च सतां सुसङ्गं। भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपाठतश्च।